ॐ श्रीपरमात्मने नमः अधः प्रथमोऽध्यायः अर्जुनविषादयोगः पदकोण्डो श्लोकम् अयनेषु च सर्वेषु यदा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि पन्नेण्डो श्लोकं तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्कं दद्मौ प्रतापवान् पदमूलो श्लोकं ततः शङ्कस्य भेर्यस्य फनवानकगोमुखः सहस्यव्यहन्यंत स शब्दस्तु मूलो भवत् पद्नाल श्लोक तत स्वेच्छे महति स्यंदने स्थितौ माधवः पांडवश्चैव दिव्ये शंकौ प्रदद्मन्तुः पदिहिनो श्लोकम् पाञ्चजन्यं सुशीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मावृकोदरः